श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे पञ्चपञ्चाशः सर्गः। निमिवसिष्ठयोः शापकथा। एष ते नृगशापस्य विस्तरोऽभिहितो मया, यद्यस्ति श्रवणे श्रद्धा शृणुष्वेहा परां कथाम्। एवमुक्तस्तु रामेण सौमित्रिः पुनरब्रवीत्, तृप्तिराश्चर्यभूतानां कथानां नास्ति मे नृपः। लक्ष्मणेनैव मुक्तस्तु राम इक्ष्वाकुनन्दनः, कथां परमधर्मिष्ठां व्याहर्तुम् उपचक्रमे। आसीद्राजा निमिर्नाम इक्ष्वाकूणां महात्मनां, पुत्रो द्वादशमो वीर्ये धर्मे च परिनिष्ठितः। स राजा वीर्यसम्पन्नः पुरं देवपुरोपमं, निवेशयामास तदा अभ्यासे गौतमस्य तु। पुरस्य सुकृतं नाम वैजयन्तमिति श्रुतं, निवेशं यत्र राजर्षिः निमिश्चक्रे महायशाः। तस्य बुद्धिः समुत्पन्ना निवेश्य सुमहापुरं, यजेयं दीर्घसत्रेण पितुः प्रह्लादयन् मनः। ततः पितरमामन्त्र्य इक्ष्वाकुं हि मनोः सुतं, वसिष्ठं वरयामास पूर्वं ब्रह्मर्षिसत्तमम्। अनन्तरं स राजर्षिः निमिरिक्ष्वाकुनन्दनः, अत्रिम् अंगिरसं चैव भृगुं चैव तपोधनम्। तमुवाच वसिष्ठस्तु निमिं राजर्षिसत्तमं, वृतोऽहं पूर्वम् इन्द्रेण अन्तरं प्रतिपालय। अनन्तरं महाविप्रः गौतमः प्रत्यपूरयत्, वसिष्ठोऽपि महातेजाः इन्द्रयज्ञम् अथाकरोत्। निमिस्तु राजा विप्रांस्तान् समानीय नराधिपः, अयजद्धिमवत्पार्श्वे स्वपुरस्य समीपतः। पञ्चवर्षसहस्राणि राजा दीक्षाम् उपागमत्। इन्द्रयज्ञावसाने तु वसिष्ठो भगवान् ऋषिः, सकाशम् आगतो राज्ञः हौत्रं कर्तुम् अनिन्दितः। तदन्तरम् अथापश्यत् गौतमेनाभिपूरितं, कोपेन महताविष्टः वसिष्ठो ब्रह्मणः सुतः। स राज्ञो दर्शनाकाङ्क्षी मुहूर्तं समुपाविशत्, तस्मिन्नहनि राजर्षिः निद्रयापहृतो भृशम्। ततो मन्युर्वसिष्ठस्य प्रादुरासीन्महात्मनः, अदर्शनेन राजर्षेः व्याहर्तुम् उपचक्रमे। यस्मात् त्वमन्यं वृतवान् माम् अवज्ञाय पार्थिव,
चेतनेन विना भूतः देहस्तव भविष्यति। ततः प्रबुद्धो राजर्षिः श्रुत्वा शापम् उदाहृतम् ब्रह्मयोनिम् अथोवाच संरम्भात् क्रोधमूर्च्छितः। अजानतः शयानस्य क्रोधेन कलुषीकृतः मुक्तवान् मयि शापाग्निं यमदण्डमिवापरम्। तस्मात् तवापि ब्रह्मर्षे चेतनेन विना कृतः देहः सुरुचिरप्रख्यः भविष्यति न संशयः। इति रोषवशादुभौ तदानीम् अन्योन्यं शिपितौ नृपद्विजेन्द्रौ सहसैव बभूवतुर्विदेहौ तत्तुल्याधिगतप्रभाववन्तौ। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 55 सर्गः।